शर्मणे ओम भुवनस्य भुवनस्य उदरनसी भुवनस्य उदरनसी भुवनस्य उदरनसी स्थाप्य ओम नमः पूर्णाय सदाय। प्रकृतते नमस्कृभ्यो नमस्कृभ्योश्चवो नमः गिरिकेभ्यो देवानां हृदयेभ्यो नमः पितृभ्यो पितृभ्यो नमः आदिहतेभ्यः। ओम प्रणादि परापद। सुपर्णा पुनः ईशमरुदां सतक्रतो अफलापुष्पायस्तपुष्पिणी बृहस्पति प्रसुदासानो मुञ्चन्तहंसः। ओम परिधासे। परमपवीतं बृहस्पतिर्दशहतं पुरस्तात् आयुषमग्रं। हे चन्नमङ्गारि सर्वदा मम गृहे सदा निस्तरा। ओम श्रीं अन्नविदेहि अन्नाधिपति मन्नप्रतापे स्वाहा। हिरण्यपुण्ये सदा पुण्यसङ्गरत्नलभे यावकागसिद्धं माता च पार्वती देवी। महालक्ष्मी हरिवल्लभे त्रिभुवनजननी वाङ्गुरिद्रप्रदानेन पुण्यकाम कुरु कुरु स्वाहा। ओम ह्रीं क्लीं ओम ह्रीं दुर्गाभ्य नमः। आवाहिताभिकृतमाधवाभ्यं ततः प्राणवृत्तिः सुप्रतिष्ठितो भवतः प्राणमुक्ताभ्यां दुर्गामाधवाभ्यं नमो नमः। ओम श्रीं ह्रीं क्लीं दुर्गाय नमः। उत्तराणुधाय नमः। ततः सोमरामे गन्धाय नमः। किमे गमनाय नमः। वसुमारिकाय नमः। विभीषिताय नमः। वसुमत्ते नमः। मस्तके नमो नमः। ओम महालक्ष्मी च विद्महे विष्णुब्रह्मणे धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम साङ्गसारदेवताय भगवती श्रियै नमः। श्रियम् आवाहयामि। श्रीयन्तागच्छ इहागच्छ पृथवाद्यपृथवतरस्व इदवतारिताय भगवती अन्नपूर्णात्मो महालक्ष्मी नमः। ओम गन्ध सर्वसर्वसि स्वाहा प्राणामिभ्यः स्वाहा। अपानाय स्वाहा, ज्ञानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। आचमनीयं स्वधा दासे समस्तात्। त्रिगुणखडितके पद्मपत्रा यदाघे गम्भीरा माधवीं माधवप्रिया लक्ष्मीं प्रियसतीं देवीं नमाम्यच्युतवल्लभा। ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। तुभ्यददातो श्रियं दधान अमृतत्वमायं भजन्ति ते सत्यं सवितो विदध्यो श्रियं एवैन तच्छितायामदधामि सन्ततं वचावसनकृत्यं सं। ॐ महादेव्यै च विद्महे विष्णोः पत्न्यै च धीमहि तन्नो देवसेना स्वाहा। स्वधनातर लोकमातर दृष्टिपुष्टि समादृष्टि आत्मदेवता कुलदेवताभ्य नमः। यथा देवतेनावाहयामत्रागच्छत इहागच्छत इह तिष्ठत इह सन्निर्धत मदभुजान्वित आवाहन संस्थापन सन्निधान सन्निरोधन सकलीकरण हृदयाय नमः शिरसि स्वाहा। शिखाय वषट्कवचाय नत्राभ्याङ्गोषा करतलकरपृष्ठाभ्यां अस्त्राय भटाभोर्भुवः स्वाहा। गणपति पुरसरगुर्जाय पद्मसंस्थो नमामि। ऋतके षोडशमात्राभि द्वात्रिंशत्पुरतोस्तथा चतुःषष्ट्या दिवाकराय विद्महे भाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। तस्ते प्राणा पशुष पविष्ट देवानां ऋतमङ्गलमितस्ते आत्मनवान् समभृतवान् हि निहतार्विकत्सूर्य। ते फोटो काढलं बरं चेअरमन सांगितलं तर छान होते। का गो? मग ते नंबर सुधा। मुद्दां गुणधारं मुखमासं च प्रकल्प्य पुनः जलधारम्। ॐ हिरण्यगर्भाय नमः। ॐ मरिचये नमः। ॐ आदित्याय नमः। ॐ अर्काय नमः। ॐ भास्कराय नमः। ॐ सवित्रे नमः। जन्मङ्गलं दीप्तिकरं विषाणु नन्दो प्रभङ्गे प्रवादिरूपो दुःखक्षयकारणं मां दासविदूरवरण्यं। पुनातु मन्ताः सवितोर्वरेण्यो मण्डलमज्ञा मण्डलं वेदविदो वदन्ति लयं चारणसिद्धसङ्घा योगिनां योगपुषं च सङ्घ पुनातु मन्ताः सवितोर्वरेण्यो आत्मां दासविदूर्वरेण्यं पुनातु मन्ताः सवितोर्वरेण्यो मङ्गलं देवगणैः पूजितं विप्रैस्तुतं भावनमोक्तिकोविदौ देवदेवं प्रणमामि सूर्यं पुनातु मन्ताः सवितोर्वरेण्यो आत्मां दासविदूर्वरेण्यं पुनातु मन्ताः सवितोर्वरेण्यो ॐ उदयनिवासो तप्ते हिमप्रकाशः श्रवणहन्ता सर्वलौकिकचक्षुः गगनतलविहारी बन्धो आदित्यस्य नमस्कारः जय गुरुभक्ति दिने दिने धर्मन्त्रेणानि हत्याहो सर्वसिद्धि प्रदोद्भव वायु नमस्कुर्मः हित्वा आत्मं सद्यमानः भगवती मनसां सिन्धु ओं ज्ञानिना भवतां श्रीदेवी भगवती हिता बलादकुशमुहाय महामाया प्रयच्छति हस्त विश्वागृहीत दक्षिणकाली मनसां सिन्धुमुखी दक्षिणकाली दक्षिणकाली मनसां सिन्ध्य अथवा बलिं गृहीत्वा ओम ब्रह्मादि नमस्कृभ्य एष बलिः स्वाहा इति सत्तुदुक्षु बलिं दत्त्वा बलिं दासु स्वधा ब्रह्मे नमः माहेश्वर नमः कोमार्य नमः हसुसुगुणा संवादं जिह्वार्थस्वधा औषधमादि श्रीदेवी ओम भूर्भुवः भूतेन अभिगारामि ओम नदसि क्रमस्य नामनामसि प्रियं देवानां मनाधुष्टं देवयोजनम् भूतेन अथ मिष्टान् फल फल रसायन ओम सहस्रशिखा पुरुषः सहस्राख्य सहस्रपात सहभूमिं सर्वतं सुक्षरतिष्ठिसालम् पुरुष एवेदं सर्वं भूतं यत्सभामथः हेडी पुष्पाधिवास फुल फुल लगिदिଅ ओम पुष्पेषु वसति लक्ष्मी लक्ष्मी वसति पुष्करे लक्ष्मी च वसति सोमे सोमर सदास्तु श्री सत्यनाथ क्षेत्राणि हित्वाग्निवायां मधुसूदनस्त शिरसि श्रीदेवी उत्तरे अथर्ववेदाय नमः। सन्नो देवी रविष्टयो आपो भवन्तु वेदये। ॐ वज्रपृष्ठाधाय धीमहि वसुराजाय धीमहि तन्नो सिंहः प्रचोदयात्। ॐ वज्रपृष्ठाधाय ॐ भट किस करूया सकाळी? वज्रपराळ सिंहाय।